दशमस्कन्धः अथाष्टाविंशोऽध्यायः 28th chapter. श्रीशुक उवाच एकादश्यां निराहारः समभ्यर्च्य जनार्दनम् स्नातुं नन्दस्तु कालिन्द्या द्वादश्यां जलमाविशत् तं गृहीत्वा नयद्भृत्यः वरुणस्य असरोन्तिकम् अविज्ञायासुरीं वेलाम् प्रविष्टम् उदकं निशीये शुक्रुषुहूतम् अपश्यन्तः कृष्णरामेति गोपकाः भगवान् तद् उपश्रुत्य इतरं वरुणाहृतम् तदन्तिकं गतो राजन् स्वानाम् अभयदो विभुः प्राप्तं वीक्ष्य ऋषिकेशम् लोकपालस्य पर्यया महत्या पूजयित्वा तद्दर्शन महोत्सवः वरुण उवाच अद्य मे निभृतो देहः अद्यैवार्तो अधिगतः प्रभो मत्पादभाजो भगवन् अवापुः पारमध्वनः वरुण उवाच अद्य मे निभृतो देहः अद्यैवार्थो अधिगतः प्रभो त्वत्पादभाजो भगवन् अवापुः पारमध्वनः नमस्तुभ्यं भगवते ब्रह्मणे परमात्मने न यत्र
श्रूयते माया यत्र श्रूयते माया न यत्र श्रूयते माया लोकसृष्टिविकल्पना लोकसृष्टिविकल्पना नमस्तुभ्यं भगवते ब्रह्मणे परमात्मने न यत्र श्रूयते माया लोकसृष्टिविकल्पना अजानता मामकेन अजानता मामकेन मूढेन अकार्यवेदिना मूढेन अकार्यवेदिना आनीतोऽयं तव पिता आनीतोऽयं तव पिता तद्भवान् क्षन्तुमर्हति तद्भवाञ्छन्तुमर्हति अजानता मामकेन मूढेन अकार्यवेदिना आनीतोऽयं तव पिता तद्भवाञ्छन्तुमर्हति ममाप्यनुग्रहं कृष्ण माप्यनुग्रहं कृष्ण कर्तुमर्हसि अशेषदृक् कर्तुमर्हसि अशेषधृक् गोविन्दनीयतामेष गोविन्दनीयतामेष जाते पितृवत्सला पिता ते पितृवत्सला ममाप्यनुग्रहं कृष्ण कर्तुमर्हसि अशेषधृक् गोविन्दनीयतामेष पिता ते पितृवत्सला श्रीशुक उवाच श्रीशुक उवाच एवं प्रसादितः कृष्णः एवं प्रसादितः कृष्णः भगवान् ईश्वरेश्वरः भगवान् ईश्वरेश्वरः आदायागात् स्वपितरम् आदायागात् स्वपितरम् बन्धूनां चावहन्मुदम् बन्धूनां चावहन्मुदम् श्रीशुक उवाच एवं प्रसादितः कृष्णः भगवान् ईश्वरेश्वरः आदायागात् स्वपितरम् बन्धूनां चावहन्मुदम् मन्दस्तु अतीन्द्रियं दृष्ट्वा नन्दस्तु अतीन्द्रियं दृष्ट्वा लोकपालमहोदयम् लोकपालमहोदयम् कृष्णे च सन्नतिं तेषाम् कृष्णे च सन्नतिं तेषाम् ज्ञातिभ्यो विस्मितो ब्रवीत् ज्ञातिभ्यो विस्मितो ब्रवीत् नन्दस्तु अतीन्द्रियं दृष्ट्वा लोकपालमहोदयम् कृष्णे च सन्नतिं तेषाम् ज्ञातिभ्यो विस्मितो ब्रवीत् ते तु औत्सुक्यधियो राजन् औत्सुक्यधियो राजन् मत्वा गोपाः तमीश्वरम् गोपातमीश्वरम् अपि न स्वगतिं सूक्ष्माम् अभिनस्वगतिं सूक्ष्माम् पादास्यन्नदीश्वरः उपादास्यन्नधीश्वरः मत्वा गोपातमीश्वरम् अभिनस्वगतिं सूक्ष्माम् उपादास्यन्नधीश्वरः इति स्वानां स भगवान् विज्ञाय अखिलदृक् स्वयम् सङ्कल्पसिद्धये तेषाम्
कृपयैतद् अचिन्तयत् एतत् अचिन्तयत् कृपयैतत् अचिन्तयत् विश्वानां स भगवान् दिव्यायाखिलदत् स्वयं सङ्कल्पसिद्धये तेषां कृपयैतत् अचिन्तयत् जनो वै लोक एतस्मिन् वै लोक एतस्मिन् जनो वै लोक एतस्मिन् अविद्या कामकर्मभिः अविद्या कामकर्मभिः उच्चावचासु गतिषु उच्चावचासु गतिषु न वेदस्वां गतिं भ्रमन् वेदस्वां गतिं भ्रमन् न वेदस्वां गतिं भ्रमन् जनो वै लोक एतस्मिन् अविद्या कामकर्मभिः उच्चावचासु गतिषु न वेदस्वां गतिं भ्रमन् इति सञ्चिन्त्य भगवान् इति सञ्चिन्त्य भगवान् महाकारुणिको हरिः महाकारुणिको हरिः दर्शयामास लोकं स्वम् दर्शयामास लोकं स्वम् गोपानां तमसः परम् गोपानां तमसः परम् इति सञ्चिन्त्य भगवान् महाकारुणिको हरिः दर्शयामास लोकं स्वम् गोपानां तमसः परम् सत्यं ज्ञानम् अनन्तं यत् ज्ञानम् अनन्तं यत् सत्यं ज्ञानम् अनन्तं यत् ब्रह्म ज्योतिः सनातनम् ब्रह्मज्योतिः सनातनम् यद्धि पश्यन्ति मुनयः यद्य पश्यन्ति मुनयः मुनापाये समाहिताः गुणापाये समाहिताः सत्यं ज्ञानम् अनन्तं यत् ब्रह्मज्योतिः सनातनम् यद्धि पश्यन्ति मुनयः गुणापाये समाहिताः ते तु ब्रह्महृदं नीताः मग्ना कृष्णेन च उद्धृताः ददृशुर्ब्रह्मणो लोकम् यत्रा क्रूरोद्यगात् पुरा कृष्णेन च उद्धृताः ददृशुर्ब्रह्मणो लोकम् यत्रा क्रूरोद्यगात् पुरा नन्दादयस्तु तं दृष्ट्वा परमानन्दनिर्वृताः कृष्णं च तत्र छन्दोभिः स्तूयमानं सुविस्मिताः नन्दादयस्तु तं दृष्ट्वा परमानन्दनिर्वृताः कृष्णं च तत्र छन्दोभिः स्तूयमानं सुविस्मिताः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे अष्टाविंशोऽध्यायः श्रीमद्भागवते महापुराणे
संहितायां दशमस्कन्धे